ओम शुक्लाम्रधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदिविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलात्मसञ्चारि श्रीकृष्णाख्यं परं महः। ध्यात्वा गोवर्धन सुधी स्तनुते न्यायबोधिनी। मम शब्दः सम्यगेव श्रूयते खलु? आम् महोदय। ह्यः तावत् अतिव्याप्त्यव्याप्ति असम्भव दोषाणां सामान्यतया विवरणं लक्षणञ्च उक्तम्। इदानीं तस्यैव निष्कृष्टं लक्षणम् अग्रे उच्यते। अतिव्याप्त्यव्याप्त्यसम्भवानां निष्कृष्टलक्षणं तु इत्यादि ग्रन्थेन तत्र भवति किम्? अतिव्याप्तेर्लक्षणं लक्ष्यतावच्छेदकसमानाधिकरणत्वे सति लक्ष्यतावच्छेदकावच्छिन्नप्रतियोगिताकभेदसामानाधिकरण्यम् इति। पुनः किं? लक्ष्यतावच्छेदकसमानाधिकरणत्वे सति इति, लक्ष्यतावच्छेदकसमानाधिकरणत्वं लक्षतावच्छेदकसमानाधिकरण्यं नाम किम् इति चेत् किमिति तन्निष्ठाधेयतानिरूपित अधिकरणतावन्निष्ठाधिकरणतानिरूपित अधेयता इति सामानाधिकरण्यं नाम किम् इति पूर्वम् उक्तम्। इदानीं तत्रैव उच्यते लक्ष्यतावच्छेदकसामानाधिकरण्यम्। अत्र किं? लक्ष्यतावच्छेदकस्य सामानाधिकरण्यं कुत्र भवेत् इत्युक्तौ लक्षणत्वेन अभिप्रेते इत्यर्थः। इदानीम् अतिव्याप्तेः उदाहरणं किम् इति चेत् गोः शृङ्गित्वं लक्षणम् उक्तं चेत् अतिव्याप्तिरूपदोषो भवति इत्युच्यते। तर्हि शृङ्गित्वे लक्षतावच्छेदकसामानाधिकरण्यम् अपेक्षते। प्रकृते कस्य लक्षणमिदम् इति चेत् गोः लक्षणम्। अतः लक्ष्या गौः लक्ष्यतावच्छेदकं गोत्वं, गोत्वस्य सामानाधिकरण्यं शृङ्गित्वे अपेक्षते। इदानीं गोत्वस्य सामानाधिकरण्यं शृङ्गित्वे अस्ति वा, अस्ति वा न वा? अस्ति वा गोत्वसामानाधिकरण्यम्? नास्ति। गोत्वसामानाधिकरण्यं शृङ्गित्वे नास्ति वा? गोत्वं कुत्र अस्ति? गवि अस्ति। गवि शृङ्गित्वमस्ति वा? अस्ति अस्ति अस्ति। अतः लक्ष्यतावच्छेदकसामानाधिकरण्यम् अस्ति। तर्हि लक्षता नाम गोत्वसामानाधिकरण्यं शृङ्गित्वे अस्ति। गोत्वनिष्ठ आधेयतानिरूपित अधिकरणतावती गौ, तन्निष्ठ नाम पुनः तादृशगोनिष्ठ अधिकरणतानिरूपित अधेयता इति इदं शृङ्गित्वे अस्ति। अतः लक्षतावच्छेदकसामानाधिकरणत्वे अस्ति। लक्षतावच्छेदकसामानाधिकरण्यं शृङ्गित्वे अस्ति इत्यादि। अनन्तरं किमस्ति? अनन्तरं तदुत्तरं लक्षतावच्छेदकावच्छिन्नप्रतियोगिताकभेदसामानाधिकरण्यं। पुनः लक्षतावच्छेदकावच्छिन्नप्रतियोगिताकभेदसामानाधिकरण्यम्। इदानीं लक्षतावच्छेदकावच्छिन्नप्रतियोगिताकः भेदः इत्यस्य कः अर्थः? प्रकृते लक्षतावच्छेदकं किं? गोत्वं। गोत्वावच्छिन्नप्रतियोगिताकः भेदः नाम गोत्वावच्छिन्ना या प्रतियोगिता, किन्निष्ठा भवति सा प्रतियोगिता गोत्वावच्छिन्ना? गोनिष्ठा प्रतियोगिता। अतः तर्कप्रवेशस्य अभ्यासः अवश्यं कार्यः इति अवगम्यते अनेन। तर्हि गौः लक्ष्या लक्षतावच्छेदकं गोत्वम्, एवमेव गौः प्रतियोगी, गौः प्रतियोगि, गौः प्रतियोगित्वे प्रतियोगिता गोनिष्ठा।
प्रतियोगितावच्छेदकं गोत्वम् अतः गोत्वावच्छिन्ना प्रतियोगिता अवगतम् तथा च गोत्वावच्छिन्न प्रतियोगिता कः भेदः इत्युक्तौ गौर्ण इति भेदः ईदृश भेदः गौर्ण इति एतादृश भेदः कुत्र विद्यते गौर्ण इत्युक्ते किं गौर्ण एवं हाँ किम आशय कहा आशय है तस्य गौरण इत्यस्य कि हाँ प्रतिति घटा पटो ना इत्युच्यते खलु एवं घटा हवा किंचित् ध्वनि ही मध्य मध्य गच्छति अतः घटा हा पटो भवति वा ना तरी किम उच्यते घटा हा पटो ना इति खलु उच्यते एवं हाँ तरी तत्र कहा आशय घटा पटो न इत्यस्य कहा आशय घटे पटत्वम न स्यात् घटे पट भेदः अस्ति इत्यर्थः एवं घटे पट भेदः अस्ति इत्यर्थः अथवा घटः पटाद् भिन्नः इति वा अर्थः तद्वत् गौर्ण इति उच्यते चेत् गो भेदः उच्यते गौर्ण इति प्रतीत्या गो एतादृश गो भेदः कुत्र अस्ति गोः त्यक्त्वा सर्वत्रैव सर्वत्र नाम इदानीम् इदं द्रष्टव्यम् इदानीं लक्षितावच्छेदकावच्छिन्न प्रतियोगिताक भेद सामानाधिकरण्यं पुनः सामानाधिकरण्यम् आगतं कुत्र एतादृशं सामानाधिकरण्यम् अपेक्षते इति चेत् लक्षणत्वेन अभिप्रेयते इदानीं लक्षणत्वेन किम् अभिप्रेतं शृङ्गित्वम् अभिप्रेतं शृङ्गित्वम् अथ च गोर्भेदः इदं द्वयं कुत्र अस्ति शृङ्गित्वं गोर्भेदः कथं प्राणि कुत्र मेषः मेषः मेषु प्राणिषु उपदृश्यते महिष्यादौ गवेतरेषु गवेतरेषु इति वक्तुं नैव शक्यते यतः द्वयमपि अपेक्षितम् अस्तु अस्मासु गोभेदः अस्ति किन्तु शृङ्गित्वं नास्ति एवं खलु अतः कुत्र इत्युक्तौ महिष्यादौ इति वक्तव्यं तर्हि अत्र सामानाधिकरण्यं कथं सम्पादनीयम् इदानीं गोत्वावच्छिन्न प्रतियोगिताक भेदनिष्ठ आधेयतानिरूपित अधिकरणता कुत्र महिष्यादौ खलु महिष्यादौ तथा च गोत्वावच्छिन्न प्रतियोगिताक भेदनिष्ठ आधेयतानिरूपित अधिकरणतावत् महिष्यादिनिष्ठ अधिकरणतानिरूपित आधेयता इति इदं कुत्र अस्ति शृङ्गित्वे अस्ति अवगतम् अतः शृङ्गित्वे अतिव्याप्तिरूपदोषोऽस्ति इत्युच्यते अतिव्याप्तेः निष्कृष्टं लक्षणमिदं सञ्जातं किमिदं लक्षितावच्छेदकसमानाधिकरणत्वे सति लक्षितावच्छेदकावच्छिन्न प्रतियोगिताक भेदसामानाधिकरण्यम् तस्य विवरणं किम् इति चेत् लक्षितावच्छेद आधेयतानिरूपित अधिकरणतावन्निष्ठ अधिकरणतानिरूपित आधेयत्वे सति लक्षितावच्छेदकावच्छिन्न प्रतियोगिताक भेदनिष्ठ आधेयतानिरूपित अधिकरणतावन्निष्ठ अधिकरणतानिरूपित आधेयता इदं लक्षणं केनचित् वक्तुं शक्यते वा एकवारं निष्कृष्टस्वरूपं किमपि नास्ति सामानाधिकरण्यं नाम किमिति आगच्छति चेत् सुतरा इदम् अत्यन्तं सुलभमस्ति सामानाधिकरण्यं नाम किं स्मर्यते वा तन्निष्ठ आधेयता निरूपित अधिकरणतावन्निष्ठ अधिकरणताव अधिकरणता निरूपित आधेयता हा इति खलु तत् इत्यस्य स्थाने लक्षितावच्छेदकम् इति स्थापयतु तावदेव तदा कथं भवति केनापि वक्तुं शक्यते येन केनापि वक्तुं शक्यते लक्षितावन्निष्ठ आधेयता निरूपित अधिकरणतावच्छेदकनिष्ठ
लक्ष्य तावत् छेदक निष्ठ अधेयता निरूपित अधिकरण तावन् निष्ठ अधिकरणता निरूपित अधेयता सम्यक् इदानीं प्रकृतस्थले गोः शृङ्गित्वं यदा लक्षणम् उच्यते तदानीं लक्षतावच्छेदकं किम् गोत्वम् यदा लक्षणम् उच्यते तदानीं लक्ष्यतावच्छेदकं किं भवति लक्ष्या गौः गोत्वं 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 भवति गोत्वं लक्ष्यतावच्छेदकं गोत्वम् इदानीं गोत्वमादाय सामानाधिकरण्यं वक्तव्यं चेत् कथम् उच्यते तदेव लक्ष्यतावच्छेदक इति स्थाने गोत्वम् इति स्थापनीयं तावदेव गोत्वनिष्ठ अधेयता निरूपित अधिकरणता अधिकरणतावत् अधिकरण अधिकरणतावत् गोनिष्ठ अधिकरणतावत् गोनिष्ठ अधेयता निरूपित अधिकरणता हाँ अधिकरणता निरूपित अधेयता इदं शृङ्गित्वे अस्ति वा एवम् इदं शृङ्गित्वे अस्ति एकवारं वदतु अधि गोत्वनिष्ठ गोत्वनिष्ठ अधिकरणता गोत्वनिष्ठ अधेयता गोत्वनिष्ठ अधेयता निरूपित अधिकरणतावत् गोनिष्ठ अधिकरणता अधेयता निरूपित अधिकरणता अधिकरणता निरूपित अधेयता इदं कुत्र शृङ्गित्वे अस्ति पृष्टं वा इदं नावगतं किं नावगतं समन्वयः नावगतः अत्र किमपि नास्ति सामानाधिकरण्यं नाम किम् एकस्मिन् द्वयोः विद्यमानता एकत्र कुत्र द्वयं किं किं द्वयं कुत्र तद्वयम् आधारः एकः कः तावदेव द्वयं किम् एकं भवति लक्षतावच्छेदकम् अपरं भवति लक्षणम् आधारः एकः एव अपेक्षते तर्हि एकस्मिन् आधारे यत्र लक्षतावच्छेदकं लक्षणञ्च अस्ति प्रकृते लक्षणं किं शृङ्गित्वं लक्ष्यतावच्छेदकं किं गोत्वम् इदं द्वयं कुत्र अस्ति गवि अस्ति कथं दीयते शास्त्रपरिभाषायां गोत्वनिष्ठ अधेयता इति प्रभृति यदस्ति तत् शास्त्रपरिभाषायां समन्वयः गोत्वनिष्ठ अधेयता निरूपित तावत् गोनिष्ठ अधिकरणता निरूपित अधेयता इदमेव लक्षितावच्छेदक सामानाधिकरण्यं नाम अवगतम् इदानीं द्वितीयदले पश्यामः द्वितीयदलं पश्यामः द्वितीयदलं कथमस्ति लक्षतावच्छेदकावच्छिन्नप्रतियोगिताकभेदसामानाधिकरण्यं सामानाधिकरण्यम् इत्यस्य स्वरूपं तु कदापि न भिद्यते सामानाधिकरण्यस्थले द्वे आधेये एकम् अधिकरणम् अन्यत् सर्वम् एतत् त्रयस्यैव अत्र व्यत्यासः प्रत्येकस्मिन् स्थले अन्यत् सर्वं तु सामानाधिकरण्यस्वरं तु तथैव अस्ति तर्हि पूर्वं प्रथमदले कथमासीत् द्वे आधेये नाम प्रथमं तावत् लक्षतावच्छेदकं द्वितीयं तावत् लक्षणम् आसीत् आधारः गौरासीत् इदानीं किं जातं प्रथम आधेयस्थले इदानीं भेदः आगतः द्वितीयाधेयं तथैव लक्षणमेव अस्ति अधिकरणं विद्यते कः भेदः यस्य कस्यापि भेदः इति न लक्ष्यस्य भेदः लक्ष्यस्य भेदः प्रकृते प्रथम आधेयत्वेन ग्राह्यः अवगतं वा तर्हि लक्ष्यभेदः इति कथमुच्यते तस्य विवरणं कथमुच्यते इति चेत् लक्ष्यभेदः नाम लक्ष्यनिष्ठ
प्रतियोगिता निरूपकः भेदः लक्ष्यनिष्ठ इदानीं लक्ष्या प्रतियोगिनी चेत् तर्हि किं भवति प्रतियोगिता लक्ष्यनिष्ठा प्रतियोगितावच्छेदकं लक्ष्यतावच्छेदकं लक्ष्यतावच्छेदकावच्छेद प्रतियोगिता लक्ष्या का गौः अतः गौः प्रतियोगित्वे अथवा गौः यदि प्रतियोगी तर्हि प्रतियोगिता गोनिष्ठा प्रतियोगितावच्छेदकं गोत्वं गोत्वावच्छिन्ना प्रतियोगिता अयमपि पूर्वः ज्ञातः एव अंशः एवं खलु पूर्वं पूर्वमेव उक्तः एव अंशः इदानीं प्रतियोगिता निरूपकत्वम् अभावे उच्यते भेदः अप्यभाव एव अयमपि ज्ञातः एव अंशः तर्हि गोत्वावच्छ प्रतियोगिता निरूपकः भेदः कीदृशः सः भेदः गौर्न इति प्रतीतिसाक्षिकः भेदः गौर्न गौः न इयं गौर्न महिषी गौर्न इति स्वीकरोतु इतोपि स्पष्टम् अपेक्षते चेत् महिषी गौर्न इति प्रतीति प्रतीत्या किं विषयीक्रियते इति चेत् किं भो अत्र अवच्छिन्नपदेन अवच्छिन्नपदस्य कः अर्थः अवच्छिन्नत्वं कुत्र प्रतियोगितायां वा अवच्छिन्नत्वं नाम तत् व्यापकत्वम् इत्यर्थः तत् पुनः कीदृशमिति विचारः मास्तु अत एव इदानीं तत् उच्यते तस्य विवरणं नैव तथा क्रियते अपेक्षिताम् अपेक्षितस्थले पुनः तस्य विवरणं भवतु इति तथा च किं जानीं गोत्वावच्छिन्नप्रतियोगिताकः भेदः इति आगतम् एतादृश भेदः कुत्र अस्ति महिष्याम् अस्ति वा न वा अस्ति एवं खलु गोः भेदः महिष्याम् अस्ति वा न वा अस्ति अस्ति अतः गोत्वावच्छिन्नप्रतियोगिताकभेदनिष्ठ अधेयतानिरूपित अधिकरणता महिषी भवति वा अधिकरणता महिष्याम् अस्ति अस्य अर्थः अयमेव खलु गौः भेदः महिष्याम् अस्ति इत्यस्य कः अर्थः शास्त्रपरिभाषायां कथं तस्य निर्वचनं क्रियते महिषी अधिकरणं सञ्जातं गौः भेदः यः अस्ति भेदः आधेयस्सञ्जातः तर्हि तादृशभेदनिष्ठ आधेयतानिरूपित अधिकरणता महिष्याम् अस्ति तावदेव पुनः महिष्यां शृङ्गित्वम् अस्ति वा न वा अस्ति तर्हि गोत्वावच्छिन्न प्रतियोगिताकभेदनिष्ठ आधेयतानिरूपित अधिकरणतावत् महिषीनिष्ठ अधिकरणतानिरूपित आधेयता इति इदमपि शृङ्गित्वे अस्ति अवगतम् अवगतं वा अवगतम् इव भाति वा अथवा नावगम्यते वा अवगतम् अवगतम् भवतु इदानीम् अतिव्याप्तेः लक्षणं जातम् अतिव्याप्तेः लक्षणं जातम् इदानीं पश्यन्तु एकस्य एकैकस्यापि लक्षणस्वरूपस्य कण्ठस्थमेव आदौ कर्तव्यम् यतः यदा अस्माभिः पठ्यते आदौ तदानीं कश्चन अवगम्यते कश्चन अंशः अनवगतः तथैव तिष्ठति तत् तथा भवतु आदौ यदि शब्दस्य स्वरूपम् आनुपूर्वी यदि मुखे अस्ति नाम यदि कण्ठे अस्ति चेत् तर्हि क्षणैः शनैः किमुच्यते आचार्यात् पादमादत्ते पादं शिष्य स्वमेधया पादं सम्ब्रह्मचारिभ्यः पादं कालान्तरेण च इति पुनः पुनः चिन्तनेन तत्र किञ्चित् स्पष्टप्रतिपत्तिर्भवति अतः लक्षणानाम् एतादृशानां कण्ठस्थम् अवश्यं कर्तव्यं तेन अस्माकमेव उपयोगो भवति इदानीन्तनकालेषु विद्याव्यवस्थायां कण्ठस्थीकरणमिति अयम् अंशः निष्कासितः बहुत्र किन्तु प्राथमिकस्तरे सर्वत्र नापेक्षते किन्तु प्राथमिकदशायां तु कण्ठस्थीकरणम् अत्युपयोगी भवति भवतु द्वितीयं लक्षणं किमस्ति अव्याप्तेर्लक्षणम् उच्यते किमिति
लक्ष्यतावच्छेदक समानाधिकरणत्वे सति लक्ष्यतावच्छेदक समानाधिकरण अत्यंताभाव प्रतियोगित्वम् इति अव्याप्ति अव्याप्तेः इदं किम् उदाहरणं किमस्ति अव्याप्तेः गोः नीलरूपवत्त्वम् इत्युक्तम् गोः नीलरूपवत्त्वम् अव्याप्तेः उदाहरणमस्ति तर्हि लक्ष्यतावच्छेदकं किं गोत्वं गोत्वसामानाधिकरण्यं नीलरूपे अस्ति वा न वा अस्ति गोत्वं नीलगवि अस्ति गोत्वं नीलगवि अस्ति नीलरूपमपि अस्ति अतः किं जायते लक्षतावच्छेदकसामानाधिकरण्यं नाम पुनः पूर्वोक्तवदेव गोत्वनिष्ठ आधेयतानिरूपिताधिकरणतावत् नीलगोनिष्ठ अधिकरणतानिरूपित आधेयता इदं नीलरूपे अस्ति द्वितीयं तु दलं किञ्चित् भिन्नं किमस्ति लक्ष्यतावच्छेदकसमानाधिकरणः यः अत्यन्ताभावः तत्प्रतियोगित्वम् इत्युच्यते इदानीं नीलरूपवत्त्वं कुत्र नास्ति कीदृशकवि नीलरूपं नास्ति श्वेतकवि नीलरूपं नास्ति श्वेतकवि गोत्वमस्ति वा अतः लक्ष्यतावच्छेदकं गोत्वं गोत्वनिष्ठ आधेयतानिरूपित अधिकरणतावती श्वेतगौः अधिकरणतावान् वा अधिकरणतावती वा श्वेतगौः तादृशश्वेतगोनिष्ठ अधिकरणतानिरूपित आधेयतावान् यः अत्यन्ताभावः श्वेतगपि विद्यमानः अभावः अत्यन्ताभावः कः सः श्वेतगवि नीलरूपं नास्ति अतः श्वेतगोनिष्ठ अधिकरणतानिरूपित आधेयतावान् यः अभावः अत्यन्ताभावः नीलरूपात्यन्ताभावः नीलरूप अत्यन्ताभावः नीलरूपात्यन्ताभावस्य प्रतियोगी किम् घटाद्भावस्य प्रतियोगी घटः नीलरूपमेव अभावः सः प्रतियोगी इत्युच्यते प्रतियोगी नाम सः एव खलु यस्य अभावः सः प्रतियोगी घटस्य अभावः चेत् घटः प्रतियोगी तद्वत् नीलरूपाभावस्य प्रतियोगी किम् नीलरूपम् अतः तादृश अत्यन्ताभावप्रतियोगित्वम् इदं नीलरूपे अस्ति लक्ष्यतावच्छेदकं गोत्वं गोनिष्ठ गोत्वनिष्ठ आधेयतानिरूपित अधिकरणतावत् श्वेतगोनिष्ठ अधिकरणतानिरूपित आधेयतावान् अत्यन्ताभावः नीलरूपं नास्ति इत्यत्यन्ताभावः तादृश अत्यन्ताभावप्रतियोगित्वं नीलरूपे इति समन्वयः पुनः पुनः इदम् एकवारं शृण्वन्तु अनन्तरं श्रुत्वा विलिख्य समन्वयादिकं कृत्वा तत् द्वित्रिवारं तस्य आवर्तिं कुर्वन्तु तदानीमेव बुद्धौ गच्छति अन्यथा तूष्णीं तत्र स्थित्वा आलोचनेन किमपि न भवति यतः इदं सर्वं किमस्ति पारिभाषिकपदानि सन्ति अत्र अत्र विषयः किमपि मौलिकः विषयस्तु अत्यन्तं सुलभः अस्ति अत्र कः क्लेशः अस्माकम् इत्युक्तौ शास्त्रपरिभाषायाः अवगमने एव क्लेशः अनुभूयते खलु यतः नूतनः विषयः इति अतः किं कर्तव्यम् इदं सर्वम् एकवारं विलिख्य दृष्ट्वा तदेव पुनः पञ्चवारं वा दशवारं वा उच्यते चेत् तदानीं बुद्धेः अभ्यासः भवति आदौ प्रथमवारं यदा टेबल्स् इत्यादिकं उच्यते चेत् क्लेशः एव भवति यदा तस्य रटनादिकं कृत्वा भवति चेत् तदुत्तरं झटिति तत् अवबुद्धमेव भवति तद् अभ्यासवशादेव भवति तद्वदेव प्रकृतेपि अतः अस्य सर्वस्यापि अभ्यासः कार्यः अन्यथा सर्वत्र क्लेशः एव अनुभूयते आदौ यदि अभ्यासः क्रियते चेत् सम्यक् तदा उत्तरम् अग्रे तावत् वेगेन ग्रन्थः गच्छति जातं खलु तदुत्तरं व्यापकत्वं नाम किञ्चिदस्ति
तत् वक्तव्यमस्ति तेन विना अग्रे ग्रन्थः नैव गच्छति व्यापकत्वं व्यापकत्वं नाम इदानीं वह्निधूमयोः व्यापकत्वमस्ति इत्युच्यते यत्र यत्र धूमः तत्र वह्निः इत्यस्ति खलु यत्र यत्र धूमः तत्र वह्निरित्यस्ति तत्र धूमव्यापकत्वं वह्नौ इति उच्यते वह्निः व्यापकः धूमः व्याप्यः अधिकदेशवृत्तिः व्यापकः न्यूनदेशवृत्तिः व्याप्यः इत्युच्यते अस्य किञ्चित् निष्कृष्टं स्वरूपम् उच्यते तन्निष्ठ आधेयतानिरूपित अधिकरणतावन्निष्ठ अधिकरणतानिरूपित आधेयतावत् अत्यन्ताभाव अप्रतियोगित्वम् इति अस्य किमपि तथा क्लेशः किमपि नास्ति अत्र इदानीं धूमं स्वीकुर्मः धूमस्य अधिकरणं यद्यद्वा भवतु पर्वतः भवतु महानसः भवतु चत्वरः भवतु सर्वत्र कीदृशः अभावः न भवति धूमस्य अधिकरणे कः अभावः न भवति कस्य अभावः न भवति अथवा वह्नेरभावः न भवति वह्नेः अभावः न भवति तर्हि धूमाधिकरणे विद्यमानः अत्यन्ताभावः इत्युक्तो वह्नेः अत्यन्ताभावः सम्भवति वा धूमाधिकरणे महानसादौ वह्नेः अभावः अस्ति वा नास्ति नास्ति वह्नेरभावो नास्ति यतः तत्र वह्निरस्ति खलु धूमाधिकरणे वह्निरस्ति सर्वत्र अतः धूमाधिकरणे विद्यमानस्य अभावस्य अभावः कीदृशः अभावः उदासीन अभावः उदासीनपदार्थस्य अभावो नाम घटाभावः पटाभावः यत्किञ्चित् वह्नेस्तु अभावः न भवति तर्हि किं जातं धूमाधिकरणे विद्यमान अभावस्य प्रतियोगी उदासीनपदार्थः भवति वह्नि नाम धूमाधिकरणे महानसादौ विद्यमानः अभावः घटाभावः इति स्वीकुर्मः तादृशघटाभावस्य प्रतियोगी घटः भवति घटाभावस्य अप्रतियोगी प्रतियोगी न भवति किं न भवति वह्निः प्रतियोगी न भवति घटाभावस्य प्रतियोगी घट एव तद्भिन्नः वह्निः अतः वह्निः किं सञ्जातः अप्रतियोगी घट अभाव अप्रतियोगी सञ्जातः तथा च धूमाधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगी वह्निः इति भवति तर्हि वह्नेः इदमेव व्यापकत्वम् अप्रतियोगित्वपर्यन्तं यदस्ति इदमेव व्यापकत्वम् इत्युच्यते इदमेव व्यापकत्वम् इत्युच्यते अतः लिखतु एकवारं स्वरूपं वक्ष्यामि तन्निष्ठ लिखन्तु तन्निष्ठ आधेयतानिरूपित अधिकरणतावन्निष्ठ अधिकरणतानिरूपित आधेयतावत् अत्यन्ताभाव अप्रतियोगित्वम् परं दृष्ट्वा पठन्तु यल्लिखितम् तन्निष्ठ आधेयता निरूपित अधिकरणता वन्निष्ठ अधिकरणता निरूपित आधेयतावत् अत्यन्ताभावः अप्रतियोगित्वम् अत्यन्ताभावाप्रतियोगित्वम् एकमेव अत्यन्ताभाव एकं पदमुच्यते इदमेकमेव पदमस्ति अत्र पश्यतु इदं समस्तम् एकं पदम् ज्ञायते वा इदानीं समासाः कथं भवन्ति इति बहवः समासाः विद्यन्ते समासघटितं समस्तपदमिदम् अतः इदानीम् अस्य स्वरूपं ज्ञायते चेत् इदानीं तत् इत्युच्यते खलु तत् प्रथमतच्छब्देन धूमः ग्राह्यः
धूमनिष्ठ आधेयता निरूपित अधिकरणतावत महानसादि अधिकरणतावत महानसादि निष्ठ अधिकरणता निरूपित आधेयतावान यह अभावः सह घटाभावः तादृश घटाभावस्य प्रतियोगी घटः अप्रतियोगी वह्निः इति अप्रतियोगित्वं वह्नौ इदमेव व्यापकत्वं नाम अपेक्षितं चेत् इदमेव लिखन्तु अपेक्षितं चेत् मया यद् विवरणं दत्तं तदेकवारं श्रुत्वा यतः इदं रिकार्ड् भवति खलु तत् श्रुत्वा विलिख्य एवं रीत्या पञ्चशान् उदाहरणानि विलिख्य स्थापयन्तु तदानीं किञ्चित् अवगतं वा अनवगतं वा का स्थितिरिति मयापि ज्ञातम् अतः आदौ इदानीं व्यापकत्वस्य व्यापकत्वस्य स्वरूपं सम्यक् भवति चेत् तदुत्तरम् असम्भवस्य लक्षणं ज्ञातुं शक्यते यतः असम्भवलक्षणं व्यापकत्वघटितमस्ति तर्हि आदौ व्यापकत्वस्य स्वरूपं किञ्चित् तस्य उदाहरणानि च विलिख्य तत्र स्थापयन्तु